शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपोधूटीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीनस्य बीजाय चूडामणीकृतविधुर्बलयीकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डिता लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधो विधुरव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषं मितेन वचसा ज्ञात्वा शेषं मतं मितेन वचसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। आनेयं तत्र त्रेधा विकल्पे तृतीयः कल्पः किमिति प्रतियोगितावच्छेदकं यद्यत् किञ्चित् तदवच्छिन्नानधिकरणत्वं हेतुमतः इति यद्यर्थः स्वीक्रियते चेत् कपिसंयोगाभावान् आत्मत्वादित्यादा व्याप्तिः तत्र आत्मवृत्ति कपिसंयोगाभावाभावः कपिसंयोगः तस्य च गुणत्वात् तत्प्रतियोगितावच्छेदकं गुणसामान्याभावत्वमपि तदवच्छिन्नानधिकरणत्वं हेत्वधिकरणस्य आत्मनः इति। नाम तत्र साध्याभावः लक्षणघटकः स्यात्। कपिसंयोगाभावः साध्यं तदभावः साध्याभावः तर्हि सः कपिसंयोगरूपः कपिसंयोगश्च गुणः। अतः तत्र तस्य प्रतियोगी कपिसंयोगात्मकद्वितीयाभावस्य प्रतियोगी कपिसंयोगाभावः तदवच्छेदकं तन्निष्ठप्रतियोगितायाम् अवच्छेदकं यद्यत् किञ्चित् इत्यनेन यथा कपिसंयोगाभावत्वं प्रतियोगितावच्छेदकं भवति तद्वदेव गुणसामान्याभावत्वमपि। किमर्थं कपिसंयोगः गुणः अतः तदभावत्वमपि तत्र प्रतियोगितावच्छेदकं। गुणसामान्याभावत्वावच्छिन्न अनधिकरणं हेत्वधिकरणं भवति। यतः गुणसामान्याभावस्य अधिकरणं किं भवति गुणादि गुणे गुणानङ्गीकारः तद्भिन्नं यद् हेत्वधिकरणम् आत्मत्वाधिकरणम् आत्मा तद्वृत्तिः यः अभावः कपिसंयोगात्मकः अभावः इति कृत्वा साध्याभावस्य लक्षणघटकत्वात् अव्याप्तिः इत्यतः इति। तृतीय विवक्षानुसरणे समाधत्ते यादृशेति। अतः तर्हि कथं तत्र प्रतियोग्यनधिकरणत्वं वक्तव्यम् इति चेत् यादृशप्रतियोगितावच्छेदकावच्छिन्नानधिकरणत्वं हेतुमतः तादृशप्रतियोगिता अनवच्छेदकत्वस्य विवक्षितत्वात्। तर्हि यादृश्याः प्रतियोगितायाः अवच्छेदकावच्छिन्नानधिकरणत्वं हेतुमतः तादृशप्रतियोगिता प्रतियोगितावच्छेदकता अनाश्रयत्वं कुत्र साध्यतावच्छेदके। तर्हि यादृशप्रतियोगितावच्छेदकावच्छिन्नानधिकरणत्वं हेतुमतः तादृशप्रतियोगिता अनवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्नसामानाधिकरण्यं। तर्हि प्रकृते यद्यपि गुणसामान्याभावत्वावच्छिन्नानधिकरणत्वं हेतुमतः इत्युच्यते तर्हि तादृशप्रतियोगिता इत्यनेन किं स्वीक्रियते गुणसामान्याभावत्वावच्छिन्ना प्रतियोगिता इति स्वीक्रियते। तदनाश्रयत्वं तादृशप्रतियोगिता अनवच्छेदकम् एव कपिसंयोगाभावत्वरूपं साध्यतावच्छेदकं भवति। गुणसामान्याभावत्वं न प्रकृते साध्यतावच्छेदकं कपिसंयोगाभावत्वं साध्यतावच्छेदकं। तर्हि गुणाभावो नास्ति इत्यभावः तत्र आत्मनि वर्ततां कपिसंयोगाभावो नास्ति इत्यभावः न स्यात् इति खलु अभिप्रेतं तत्र। तर्हि तत्र किं जातम् इदानीं यादृशप्रतियोगिता इत्यनेन यदि गुणसामान्याभावत्वावच्छिन्ना प्रतियोगिता स्वीक्रियते तर्हि तादृशप्रतियोगिता अनवच्छेदकमेव प्रकृते साध्यतावच्छेदकीभूत कपिसंयोगाभावत्वं भवति इत्यतः तत्र अव्याप्तिर्नास्ति इति विवक्षितत्वात्। अप्रतियोगिपदेन विवक्षितत्वात् कपिसंयोगाभावान् आत्मत्वादित्यादौ गुणसामान्याभावत्वावच्छिन्नप्रतियोगितायाः एव यादृशप्रतियोगितापदेन उपादातुं शक्यतया तदनवच्छेदकत्वस्य कपिसंयोगाभावत्वे सत्त्वात् नाव्याप्तिरिति भावः जातः। अत्र च यद्धर्म विशिष्ट अनधिकरणत्वं हेत्वधिकरणस्य तद्धर्म भिन्न साध्यतावच्छेदकावच्छिन्न सामानाधिकरण्यस्य लघोः निर्दुष्टत्व संभवेपि यथासन्निवेशे नवैयर्थमिति भावः। पुस्तकस्य यादृशप्रतियोगितावच्छेदकावच्छिन्नानधिकरणत्वं हेतुमतः तादृशप्रतियोगिता अनवच्छेदकं यत् साध्यतावच्छेदकम् इत्यपेक्षया यादृशधर्म विशिष्टानधिकरणत्वं हेतुमतः तद्धर्म भिन्नं यत् साध्यतावच्छेदकम् इति निवेश्यते चेत् शरीरगतं लाघवं यद्यपि अस्ति
तथापि प्रकृतकथनेनापि क्लेशः नास्ति इति कृत्वा स्वीक्रियते। यथा सन्निवेशे नाम यथा पूर्वमूले उक्तं तथा स्वीकारे अपि दोषः। वस्तुतः एवमपि वक्तुं शक्यते इति विकल्पः अपि सूच्यते। यद्धर्मविशिष्टानधिकरणत्वं हेतुवतः तद्धर्मभिन्नं यत् साधितावच्छेदकम् इत्यपि वस्तुतः वक्तुं शक्यते इति अभिप्रायः। एवमुच्यते चेदपि कालो घटवान् कालपरिमाणात् इत्यत्र प्रतियोगिव्यधिकरणाभावः प्रसिद्धिः। किमर्थम्? हेत्वधिकरणस्य महाकालस्य जगदाधारतया सर्वेषामेव अभावानां साधितावच्छेदकसम्बन्धेन कालिकविशेषणतया प्रतियोग्यधिकरणत्वात्। प्रकृते किम् उक्तं? साधितावच्छेदकसम्बन्धेन प्रतियोग्यधिकरणत्वम् उक्तं पूर्वं। किमर्थम्? तत्रैव तेन ज्ञानवान् सत्त्वात्, ज्ञानवान् सत्त्वात् इत्यत्र विषयितया प्रतियोग्यधिकरणमेव भवति इति अतिव्याप्ति स्यात्। ज्ञानवान् सत्त्वात् इत्यत्र अतिव्याप्तिवारणार्थं साध्यतावच्छेदकसम्बन्धेन इत्युक्तम्। तर्हि प्रकृते साध्यतावच्छेदकसम्बन्धः कालिकविशेषणता। तर्हि कालिकसम्बन्धेन सर्वमपि महाकालस्यैव अधिकरणत्वं। तर्हि कृत्वा प्रकृते किं हेत्वधिकरणं तु महाकालः कारपरिमाणात् इति उक्तं। तर्हि हेत्वधिकरणं महाकालस्य यत्किञ्चित् प्रतियोगिनः घटादीनामपि कालिकस्वरूपविशेषणता किं साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यधिकरणत्वमेव भवति इति कृत्वा तत्र साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वं हेतुमतः न सम्भवति अप्रसिद्ध्या तत्र तु व्याप्तिरस्ति एव इति आशंका। साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वविवक्षणे अव्याप्तिमाशंकते नन्विति महाकालभेदविशिष्टघटाभाव इति आशंकायां ननु कालो घटवान् कालपरिमाणादित्यत्र अव्याप्तिः इति चेत् अत्र केचित् इत्यनेन किमुच्यते महाकालभेदविशिष्टघटाभावस्तत्र प्रतियोगी व्यधिकरणः। महाकालस्य घटाधारत्वेपि महाकालभेदविशिष्टघटा अनाधारत्वात् महाकाले महाकालभेद अभावात्। नाम स्वरूपसम्बन्धेन महाकालभेदविशिष्टः यः घटः, महाकालः भेद किं महाकालः घटः वा न भवति, अतः घटः महाकालो न इति भेदः अस्ति। तर्हि स्वरूपसम्बन्धेन महाकालभेदविशिष्टः यः घटः सः महाकाले वर्तते वा? विशिष्टं न भवति। विशेषणं महाकालभेदः महाकाले न वर्तते। महाकालो न इति भेदविशिष्टः घटः महाकाले न वर्तते। अतः प्रतियोग्यनधिकरण हेत्वधिकरण वृत्तिः अभावः महाकालभेदविशिष्टघटाभावः इति कृत्वा तत्र अव्याप्तिर्वार्यते इति केषाञ्चन मतानुसारेण। महाकालभेदविशिष्टघटाभाव इति अभावीयविशेषणता घटितसामानाधिकरण्यसम्बन्धेन महाकालभेदविशिष्टस्य घटस्य अभावः। महाकाले महाकालभेदाभावात् अभावीयविशेषणता सम्बन्धेन महाकालभेदाभावात् इत्यर्थः। नाम स्वरूपसम्बन्धः। कालिकविशेषणता स्वरूप दैशिकविशेषणता इति नाम विशेषणता इति वस्तुगत्या स्वरूपसम्बन्धस्य उभयत्र प्रयोगः सम्भवति। कालिकसम्बन्धोऽपि स्वरूपसम्बन्धः एव, किन्तु तस्य कालिकविशेषणता इति तस्य अर्थः। दैशिकविशेषणता इति स्वरूप वस्तुगत्या अस्माभिः यत् स्वरूपसम्बन्धः इति अभावस्य सम्बन्धः उच्यते तस्य दैशिकविशेषणता इत्यभिप्रायः। अभावीयविशेषणता नाम दैशिकविशेषणता सम्बन्धेन महाकालभेदाभावात् सामानाधिकरण्यकटकीभूतविशेषणविशेष्य सम्बन्धाभ्यां यत्र विशेषणविशेष्योभयसत्त्वं तत्रैव अधिकरणत्वोपगतः तदेव उच्यते। किमर्थं नास्ति इत्युक्ते विशेषणविशिष्टस्य नाम अत्र कया युक्त्या उच्यते महाकाले नास्ति इति? महाकाले इति कथम् इति चेत् तत्र विशेषणाभावप्रयुक्तविशिष्टाभावः। यद्यपि विशेष्यं विद्यते तथापि विशेषणाभावात् विशेषणाभावविशिष्टस्य विशिष्टस्य अभावात् इति तत्र अभिप्रायः। ननु
महाकाल मात्रवृत्ति विशेषणता संबंधेन साध्यतायां महाकाल अन्यत्व विशिष्ट घटाभावोऽपि न प्रतियोगी व्यधिकरणः तत्र तेन संबंधेन महाकाल अन्यत्व विशिष्ट घट अधिकरण अप्रसिद्धे। इदानीं किमुच्यते तत्र महाकाल मात्रवृत्ति विशेषणता नाम महाकाल मात्रवृत्ति विशेषणता एव प्रकृते साध्यतावच्छेदक संबंधः इति यदि स्वीक्रियते सर्वं महाकाले वर्तते। महाकाल भेदोऽपि महाकाले भवति। महाकाल मात्रवृत्ति भेदः महाकाले न यत्किंचित् न भवति इति जगतीतले विद्यमानः भावः वा अभावो वा सर्वोऽपि भवति इति अभिप्रायः। तर्हि किं जायते महाकालान्यत्व विशिष्ट घटः अपि तत्रैव वर्तते सोऽपि प्रतियोगी नाम इदानीं महाकालः प्रतियोग्यधिकरणः एव सञ्जातः प्रतियोग्यनधिकरणः न सञ्जातः इति कृत्वा तत्र पुनः यदि एवं रूपेण उच्यते तर्हि महाकाल मात्रवृत्ति विशेषणता संबंधेन कालो घटवान् कालपरिमाणादित्यत्र यदि साधनं साध्यते इत्युच्यते तर्हि पुनः अव्याप्तिः तदवस्थैव इत्यतः वस्तुतस्तु इत्यादिना उच्यते। वस्तुतस्तु प्रतियोगितावच्छेदक संबंधेन प्रतियोग्यनधिकरणीभूत हेत्वधिकरणवृत्त्यभावीय प्रतियोगिता सामान्ये यत्संबंधावच्छिन्नत्व यद्धर्मावच्छिन्नत्वोभयाभावः तेन संबंधेन तद्धर्मावच्छिन्नस्य तद्धेतुव्यापकत्वं बोध्यम् इति प्रतियोगिताधर्मिकोभयाभावघटितकल्पः इति उच्यते। तर्हि अत्र किं क्रियते पूर्वमुक्तं खलु प्रतियोगितावच्छेदक संबंधेनैव प्रतियोग्यनधिकरणत्वं वक्तुं शक्यते खलु। किमर्थं साध्यतावच्छेदक संबंधेन इति चेत् यदि एवं रूपेण अत्र निवेश्यते पुनः पूर्वोक्तस्थले सत्तावाञ्जाते ज्ञानवान् सत्त्वादित्यत्रैवातिव्याप्तिवारणार्थं पुनः अभावीय प्रतियोगितायां साध्यतावच्छेदक संबंधावच्छिन्नत्वं निवेशनीयं तन्निवेशने च गौरवं भवति इति अस्ति। इदानीं किं क्रियते अनागत्य तदेव स्वीकर्तव्यं तत् स्वीकृत्य कथमिदानीं भवति प्रतियोगितावच्छेदक संबंधेन प्रतियोग्यनधिकरण हेत्वधिकरणवृत्त्यभावीय साध्यतावच्छेदक संबंधावच्छिन्न प्रतियोगिता सामान्ये यद्धर्मावच्छिन्नत्व यत्संबंधावच्छिन्नत्वोभयाभावः तत्तेन संबंधेन तद्धर्मावच्छिन्न सामानाधिकरण्यं व्याप्तिः इत्येव वक्तव्यम् इत्यत्रैव पर्यवस्यति इति। वस्तुतः इति अत्र प्रतियोगितावच्छेदक संबंधेन प्रतियोग्यनधिकरण हेत्वधिकरणवृत्त्यभावीय साध्यतावच्छेदक संबंधावच्छिन्न प्रतियोगिता अनवच्छेदकत्व घटित लक्षण करणेपि कालो घटवान् कालपरिमाणादित्यादौ अव्याप्तिः तदवस्थैव साध्यतावच्छेदक संबंधावच्छिन्न तादृश प्रतियोगितायाः अप्रसिद्धेः। नाम किमर्थम् उभयाभाव घटितकल्प पर्यन्तम् अनुभावनम् प्रतियोगितावच्छेदक संबंधेन प्रतियोग्यनधिकरण हेत्वधिकरणत्यभावीय प्रतियोगिता अभावीय साध्यतावच्छेदक संबंधावच्छिन्न प्रतियोगिता अनवच्छेदकं यत् साध्यतावच्छेदकम् इति वक्तुं शक्यते खलु इति चेत् तथा स्वीकार्येपि प्रतियोगितावच्छेदक संबंधपदेन महाकाल मात्रवृत्ति विशेषणतायाः ग्रहणे पुनः कालो घटवान् कालपरिमाणादित्यत्र सर्वमपि प्रतियोगितावच्छेदकीभूत महाकाल मात्रवृत्ति विशेषणता संबंधेन प्रतियोग्यधिकरणमेव भवति हेत्वधिकरणम् अनधिकरणं यद्धेत्वधिकरणं न प्रसिद्ध्यते इति कृत्वा अव्याप्तिस्तदवस्थैवेत्यतः प्रतियोगिताया धर्मिक उभयाभावघटितकल्प पर्यन्तानुधावनम्। तर्हि तत्र किमस्ति साध्यतावच्छेदक संबंधावच्छिन्न तादृश प्रतियोगितायाः अप्रसिद्धेः अतः प्रतियोगिता धर्मिक उभयाभावपर्यन्तानुधावनम्। तर्हि कालिक संबंधेन घटस्यैव सत्वात् महाकाले घटाभावीय प्रतियोगितायां किं कालिक संबंधावच्छिन्नत्वं न प्रसिद्ध्यति। नाम तर्हि महाकाले केन संबंधेन तत्र न स्यात् संयोग संबंधेन न स्यात्। तर्हि प्रकृते अन्यः एव कश्चित् स्वीकार्यः। तर्हि तदभावीय प्रतियोगितायां कालिक संबंधावच्छिन्नत्व घटा एकसत्त्वेपि द्वयं नास्ति इति रीत्या कालिक संबंधावच्छिन्नत्वस्य सत्त्वेपि घटत्वावच्छिन्नत्वस्य अभावात् उभयाभावः संभवति। यादृशाभावीय प्रतियोगितायाम् उदासीन अभावीय प्रतियोगितायां कालिक संबंधावच्छिन्नत्व घटत्वावच्छिन्नत्वोभयाभावः प्रसिद्ध्यति इत्यतः तेन संबंधेन कालिक संबंधेन घटत्वावच्छिन्न सामानाधिकरण्यं संभवति। अतः तेन संबंधेन तद्धर्मावच्छिन्नस्य कालिक संबंधेन घटत्वावच्छिन्नस्य व्यापकत्वं प्रसिद्ध्यति इति तत्र वार्यते।
अत्र त्रयमस्ति किमिति यत्सम्बन्धावच्छिन्नत्वं यद्धर्मावच्छिन्नत्वं सामान्ये प्रतियोगिता सामान्ये इति एतेषां किमर्थं किं तत्र प्रयोजनं समवायेन वन्यभावीय प्रतियोगितायां मन्यत्वावच्छिन्नत्वसत्वात् आदौ यदि यत्सम्बन्धावच्छिन्नत्वं न निवेश्यते प्रतियोगितावच्छेदक संबंधेन प्रतियोग्यनधिकरण हेत्वधिकरणत्यभावीय प्रतियोगिता सामान्ये यद्धर्मावच्छिन्नत्वाभावः तद्धर्मावच्छिन्न सामानाधिकरण्यं व्याप्तिः अथवा तद्धर्मावच्छिन्नस्य व्यापकत्वम् इति यदि स्वीक्रियते समवाय संबंधेन प्रतियोग्यनधिकरणं यद्धेत्वधिकरणं धूमाधिकरणं पर्वतः तद्वृत्तिः यः अभावः वन्यभावः तादृशाभावीय प्रतियोगितायां किमस्ति इदानीं वह्नित्वावच्छिन्नत्वमेव अस्ति इति कृत्वा वह्नित्वावच्छिन्नस्य व्यापकत्वं न स्यात् अभावः नास्ति इति कृत्वा अतः यत् सम्बन्धावच्छिन्नत्वम् इत्यपि तत्र निवेशनीयं तर्हि तत्र संयोगसम्बन्धावच्छिन्नत्वं नास्ति यतः साध्यतावच्छेदकसम्बन्धावच्छिन्नप्रतियोगिता इत्यागच्छति तत्र संयोगसम्बन्धावच्छिन्नत्वं नास्ति इति कृत्वा संयोगसम्बन्धावच्छिन्नत्व वह्नित्वावच्छिन्नत्व उभयाभावसत्वात् वह्नित्व तस्य ग्रहणं न सम्भवति एवमेव संयोगेन घटाभावीय प्रतियोगितायां साध्यतावच्छेदक संयोगावच्छिन्नत्वस्य सत्वात् वह्निमान् धूमात् इत्यादौ अव्याप्तिवारणाय यत्सम्बन्धावच्छिन्नत्व यद्धर्मा यदि केवलं यत्सम्बन्धावच्छिन्नत्वाभावः इति यदि निवेश्यते संयोगेन घटाभावः स्वीक्रियते हेतुसमानाधिकरणः वह्निमान् धूमात् इत्यत्र तर्हि तत्र किं जातं प्रतियोगितावच्छेदक संयोगसम्बन्धेन प्रतियोगिभूतघटानधिकरणं यद्धेत्वधिकरणं वह्निः पर्वतः तद्वृत्तिर्यभावः घटाभावः तादृशाभावीय प्रतियोगितायां वह्नित्व संयोगसम्बन्धावच्छिन्नत्वमेव अस्ति इति कृत्वा तद्भावः नास्ति इति कृत्वा तस्य ग्रहणं न सम्भवति घटाभावस्यापि ग्रहणं न सम्भवति इति कृत्वा अव्याप्तिः स्यात् अतः सामान्ये इति प्रतियोगिता सामान्ये इति यदि न निवेश्यते संयोगेन घटाभावीय प्रतियोगितायां धूमत्वावच्छिन्नत्वघटितोभयाभावसत्वात् अतिव्याप्तिः नाम धूमवान् वह्नेरित्यत्र अतिव्याप्तिः तत्र वस्तुगत्या किमिति वक्तव्यम् अयोगोलके धूमसामान्याभावः विद्यते इति वक्तव्यं किन्तु तत्र प्रतियोगिता सामान्यं यदि अन्वेष्यते यत्किञ्चित् प्रतियोगिता यदि स्वीक्रियते तर्हि तत्र घटाभावीय प्रतियोगिता अपि स्वीक्रियते घटाभावोऽपि अस्ति तर्हि घटाभावीय प्रतियोगितायां संयोगसम्बन्धावच्छिन्नत्व धूमत्वावच्छिन्नत्वोभयाभावः अस्ति इति कृत्वा संयोगसम्बन्धेन धूमत्वावच्छिन्नस्य व्यापकत्वं स्यात् इत्यतः प्रतियोगिता सामान्य तर्हि सामान्यान्तर्गतः धूमाभावोऽपि प्रतियोगिता सामान्यान्तर्गता धूमाभावीय प्रतियोगिता अपि तत्र उभयमेव अस्ति उभयाभावः नास्ति इति कृत्वा न तस्य व्यापकत्वम् इति सार्थक्यम् इत्थञ्च कालो घटवान् कालपरिमाणादित्यादौ संयोगसम्बन्धेन घटाभाव प्रतियोगिनोऽपि घटस्य अनधिकरणे हेत्वधिकरणे महाकाले वर्तमानः स एव संयोगेन घटाभावः तस्य प्रतियोगितायां कालिकसम्बन्धावच्छिन्नत्व घटत्वावच्छिन्नत्वोभयाभावसत्वात् नाव्याप्तिः इति जातम् ननु प्रमेयवह्निमान् धूमादित्यादौ प्रमेयवह्नित्वावच्छिन्नत्वम् अप्रसिद्धम् गुरुधर्मस्य अनवच्छेदकत्वात् संभवते लघुधर्मे गुरोः न अवच्छेदकत्वम् इति नियमः तर्हि वह्नित्वस्य किं प्रतियोगित्व किं साध्यतावच्छेदकत्वसम्भवे गुरुभूतस्य प्रमेयवह्नित्वस्य साध्यतावच्छेदकत्वं न सम्भवति अवच्छेदकत्वमेव न सम्भवति इति कृत्वा एतादृशस्थले तु इदं लक्षणं न सम्भवति खलु इति चेत् कम्बुग्रीवादिमान् नास्ति इति प्रतीत्या कम्बुग्रीवादिमत्वावच्छिन्न प्रतियोगिता विषयीकरणेन गुरुधर्मस्याप्यवच्छेदकत्वस्य स्वीकारादिति संक्षेपः सम्भवति नास्ति इत्युक्तौ स्वीक्रियते इत्येव तस्य समाधानम् अत्र वस्तुगत्या बहु इदं न भाति तथा च अव्याप्तिर्भावः इति च कम्बुग्रीवादिमान् नास्ति इत्यादौ कम्बुग्रीवादिमत्प्रतियोगिताका भावः एव विषयः न तु कम्बुग्रीवादिमत्वे तत्प्रतियोगितावच्छेदकत्वम् अपि इत्युच्यते तदा यत्किञ्चित् घटवत्यपि कम्बुग्रीवादिमान् नास्ति इति वाक्यस्य प्रामाण्यापत्तिः इति हृदि निधाय संक्षेपः इत्युक्तमिति अतः वस्तुगत्या अत्र अस्वारस्यमस्ति तदेव अत्र सूच्यते तावत् अनेन सिद्धान्तव्याप्तिः समाप्ता